तृतीयोऽध्यायः। हरिः ॐ मा आशुः शिशानो वृषभो न भीमो गणागणः क्षोभणशरखणीनाम् संक्रन्दनो निमिख एकवीरः शतको सेना अजयत्साकमेन्द्रः संक्रन्दनेन निमिखेण जिष्णुना युत्कारेण दुःशवनेन धृष्णुना तदेन्द्रेण जयत तत्सहर्वाञ्जुदो नर इखुहस्तेन वृष्णा स इखुहस्तैः सनिखङ्गिभिर्वशीषग्गुं सृष्टा सयुध इन्द्रो गणेन सद्गो सृष्टजित्सोमपाबाहुशर्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्रान् अपबाधमानः प्रपञ्चन् सेनाः प्रमृणो जुधा जयन् समाकवेद्यवितारथानाम् बलविघ्नाय स्थवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिशतवा सहोजा जैत्रवेन्द्ररथमातिष्ठ गोवित गोत्रवेदङ्गो वेदन् वज्रबाहुं जयन्तमज्मा प्रमाणन्तमोजसा इमग्गो स जाता अनुवीरयद्वमेन्द्रगो सखायो अनुसग्गो रभद्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः उच्चवनः प्रतनाखाडयुर्योऽस्माकग्गो सेना अवतु प्रयुत्सो इन्द्र आसन्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनाम् जयन्तीनाम् मरुतो जन्तब्रह्म इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुताद्गुषर्ध उग्रम् महामनसाम् भुवनस्य वानाम् गोखो देवानाम् जयतामुदस्तात् उद्धरेखाय मघवन्ना युद्धान्युत्सत्त्वानाम् मामकानाम् मनाग्गुसि वृत्रहन् वाजिनान् वाजिनान् युद्रथानाम् जयताम् जन्तु गोखाः अस्माकमिन्द्रः समृते कुध्वजे कुस्माकञ्जा इखवस्ता जयन्तु अस्माकम् वीरा उत्तरे भवन्तस्माकुदेवा अवतावेखु अमीखाञ्चित्तम् प्रतिलोभयन्ति ग्रहाणाङ्गन्यप्वे परेहि अभिप्रेहि निर्दहरत्सुशोकैरन्ध्रेणामित्रास्तमसा सचन्ताम् वा अवसृष्टा परापतसरव्यै ब्रह्मसग्गोषिते गच्छामित्रान् प्रपद्य स्वमामीखान्तञ्चनोच्छिकः प्रेता जयता नर इन्द्रो वः शर्म यच्छतु उग्रावः सन्तु बाहवो नार्घ्याजथा सत असौ यासेना मरुतः परेखमभ्यैति न ओजसा स्पर्धमाना। ताङ्गूहत तमसा पव्रतेन जधामि अन्यो अन्यन्न जानन्न। यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव। तन्न इन्द्रो बृहस्पतिरदितिः शर्म यच्छतु विश्वाः शर्म यच्छतु। मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्तम्। पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। ॐ तत्सत्।